ಶ್ರುತಿಸ್ಮೃತಿ ಪುರಾಣಾನಾಂ ಆಲಯಂ ಕರುಣಾಲಯಂ ನಮಾಮಿ ಭಗವತ್ಪಾದ ಶಂಕರಂ ಲೋಕಶಂಕರಂ. ಅಪಾರ ಕರುಣಾ ಸಿಂಧುಂ ಜ್ಞಾನದಂ ಶಾಂತರೂಪಿಣಂ ಶ್ರೀಚಂದ್ರಶೇಖರ ಗುರುಂ ಪ್ರಣಮಾಮಿ ಮುದಾನ್ವಹಂ. केतुम् कृण्वन्नातेतवेपेशो मर्या अपेशसे समुषद्भिरजायथाः जीमूतस्येव भवति प्रतीकं यद्वर्मीयाति समदामुपस्थे अनाविद्धया तन्वादयत्वग्गासत्वा वर्माणो महिमापि पर्तु धन्वा नागा धन्वा नाजुञ्जाये मधन्वा नातीव्रः समदो जयेम धनुःशत्रोरपकामम् कृणोति धन्वा नासर्वाः प्रदिशो जयेम ते आचरन्ति समाने वयोषा माते वा पुत्रम् बिभृतामुपस्थे अपशत्रून्विध्यदाग्गा संविधाने आत्मी इमे विस्फुरन्ति अभित्रान् वक्ष्यन्ति वेदागानीगन्ति कर्णम् प्रियग्गा सखायम् परिषस्वजाना योषे वशिङ्क्ते वितताधिधन्वञ्ज्या इयग्गा समाने पारयन्ति अहिरिव भोगैः पर्येति बाहुञ्ज्याया हेतिम् परिबाधामानः हस्तघ्नो विश्वा वयुनानि विद्वान् पुमान् पुमार्गा सम्परिपातु विश्वताः बह्वीनाम् पिता बहुरस्य पुत्रश्चिश्चा कृणोति समानावगत्या इषुधिः शङ्काः प्रदानाश्च सर्वाः पृष्ठे निनद्धोदयति प्रसूतः सुपर्णम् वस्ते मृगो अस्यादन्तो गोभिः सन्नद्धा पतति प्रसूता यत्रा नरः सञ्च विचद्रवन्ति तत्रास्मभ्यमिषावः शर्मा यज्ञासन् वनस्पते गीड्वम् गोहि भूया अस्मत्साखा प्रतराणः सुवीराः गोभिः सन्नद्धो असि वीळयस्वास्थाता ते जयतु जेत्वानि रथे तिष्ठन्नयति वाजिनः पुरो यत्र यत्र कामयाते सुषारथिः अभीषूनाम् महिमानम् पनायकमनः पश्चादनो यच्छन्ति रश्मयाः आजङ्घन्ति सान्वेषान् जघना उपाजिघ्नते अश्वाजनि प्रचेतसोऽश्वान् समत्सु चोदय उपश्वासय पृथिवीमुदद्याम् पूरुत्राते मनुताम् विष्ठितम् जगाते सदुन्दुभे सजोरिन्द्रेण देवैर्दूराद्दवीयो अपाते शत्रून्